నారాయణీయం దశకం 58 त्वयि विहरणलोले बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवः स्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिनमैषी काख्यमीशां बभूवुः अनधिगतनिदाघ कौर्यवृन्दावनान्तात् बहिरिदमुपयाताः काननं देनवस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मतापा प्रसरविसरदम्भस्याकुलाः स्तम्भमापुः तदनु सहसहायैर्दूरमन्विष्य सौरे गलितसरणिमुञ्जारण्यसञ्जातखेदम् वसुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवती हि सर्वतोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे सिकिनिविहतमार्ग अर्धदग्धा इवार्ता अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनुदवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्तभाण्डीरदेशे जय जय तव माया केयमीसेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाटलादि प्रसवनिकरमात्रा ग्राह्यगर्भानुभावे त्वयि विमुखमिवोच्चैस्तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्छोषयन्तम् तव भुजवदुदञ्चद्भूरि तेजः प्रवाहं तपसमयमनैशीर्यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यबाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनबाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः सिखिकुलनवकेका काकुभिः स्तोत्रकारी स्फुटकुटजलकदम्ब स्तोमपुष्पाञ्जलिं च प्रविददनु भेजे देवगोवर्धनोऽसौ हतशरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपूरा मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यं नारायण अखिलगुरो भगवन्नमस्ते।